अभिवादे अहम अस्मि ऋचा अत्र भवतां भवतीनां च स्वागतं डीडी न्यूज वार्ता प्रसारणेऽस्मिन् अथ वार्ताः। जनसंघ संस्थापक सदस्येषु अन्यतमस्य पंडित दीनदयाल उपाध्यायस्य जन्मशताब्दीम् उपलक्ष्य प्रधानमन्त्रिणा नरेन्द्र मोदिना तस्य कृतीनां एका श्रृंखला विमोचिता। अनया तस्य विचाराणां प्रतिगृहं प्रसारो भविष्यति। अवसरेस्मिन् राष्ट्रीय स्वयं सेवक संघस्य सरकारीय वाहकः भैयाजी जोशी, भाजपा अध्यक्षः अमित शाहश्चापि उपस्थितौ आस्ताम्। जलवायु परिवर्तन विषये एकया दृश्य प्रसार वाहिन्या एकस्य वृत्तचित्रस्य प्रदर्शनावधौ साक्षात् कार्यक्रमे प्रधानमंत्री नरेन्द्र मोदी अब्रवीत् यत् जलवायु परिवर्तनस्य समाधानम् अस्माभिः संभूय करणीयम्। तेनोदीरितं यत् प्रकृतेः हानिं विनैव सर्वेषां भारतीयानां आकांक्षा प्रपूरयिष्यते। भारतीय सेना द्वारा विहितेन लक्ष्य केन्द्रित आक्रमणेन पाकिस्तानं व्याकुलं वर्तते। अधिगत वृत्तानुसारी हाफिजः सलाहुद्दीनश्च पाकिस्तानीय सैन्य संरक्षणे वर्तेते। नवदिल्ली स्थितस्य भारतीय विद्याभवनस्य प्राच्य विद्या विभागेन गतदिने संस्कृत एंड यूरोप इति विषये द्विदिवसीय अंतर्राष्ट्रीय सम्मेलनं समायोजितम्। सम्मेलनस्य प्रथमे दिने अनुष्ठितेषु विविध सत्रेषु ब्राजील, बल्गारिया, रोमानिया, अर्मेनिया, भारत देशानां शोधकर्तृभिः विद्वद्भिश्च नैकानि शोधपत्राणि प्रस्तुतानि। To the message, divine message of Sanskrit. The essence of the Indian culture, heritage, values was getting Sanskrit, of course, comes first. I've heard, you know, that Wilson has written once. That also is incorrect because Wilson has written. Teaching Sanskrit is two-folded, so to say, but what really is important is that it is being taught in Bucharest University. I did myself. I started learning myself. Later, I went to India. I spent 4 years in Calcutta, later doing my PhD there also. So I came slowly, slowly closer to the Sanskrit. Sanskrit jo hai keval Bharat nahi, pure sansar ke liye avashyak hai. Samprati Drutavartah. भाजपा अध्यक्ष अमित शाह न्यगदत् यत् साम्प्रतं जगतः समक्षं जलवायु परिवर्तन रूपेण बृहत्तमं समाह्वानं विद्यते। तेनोदीरितं यत् विषयेऽस्मिन् पंडित दीनदयाल उपाध्यायेन पूर्वमेव चिन्ता प्रकटिता आसीत्। सेनाभिः प्रोक्तं यत् कश्मीरस्य नौगाम क्षेत्रे बृहस्पतिवासरे व्यापादितानां चतुर्णाम आतंकवादिनां सकाशात् अधिगत पाकिस्तान निर्मितायुध सामग्री विषये पाकिस्तानं विरुध्य दृढं साक्ष्यं प्राप्तम्। एकेन सैन्य प्रवक्त्रा व्याहृतं यत् आतंकवादिनां सकाशात् अधिगत आयुध सामग्रीषु पाकिस्तानीय आयुध विनिर्माण्यः चिह्नं वृत्तमिदं पुष्टिकरोति। बहुजन समाज पार्टी दलस्य संस्थापकस्य कांशीरामस्य पुण्यतिथिम् उपलक्ष्य गतदिने लखनऊ नगरे समायोजिते कार्यक्रमे जनसंभ्रम पलायनं दुरापन्नम्। अस्यां दुर्घटनायां जनत्रयं मृतं, अपरे द्वाविंशतिश्च व्रणिताः संजाताः। केन्द्रीय सूचना प्रसारण मंत्री वेंकैया नायडू गतदिने चेन्नई नगरे तमिलनाडु मुख्यमंत्रिणं सम्मिल्य तस्याः स्वास्थ्य विषयं अपृच्छत्। श्रीनायडुना सूचितं यत् तस्याः स्वास्थ्ये परिष्कारः जायते। छत्तीसगढ़स्य बीजापुर जनपदे ह्यः चतुर्दश नक्सलवादिभिः आत्मसमर्पणं विहितम्। प्रशासनस्य नक्सलरुद्ध्याभियानेन अथ च पुनर्वासनीत्या प्रभावितं भूत्वा नक्सलवादिभिः आत्मसमर्पणं विधीयते। पाकिस्ताने क्वेटानगरे बलूचिस्ताने च चीनस्य समेधमानं हस्तक्षेपम् अथ च चीन पाकिस्तानयोर्मध्ये सञ्जातां आर्थिकवीथिं च विरुध्य बलूचवासिभिः प्रदर्शनं विहितम्। हैती देशे विनाशलीलां दुरापाद्य मैथु इत्याख्यः सामुद्रिक झञ्झावातः अमेरिकायाः दक्षिणीय कैरोलिनां सम्प्राप्तः। झञ्झावातस्य तीव्रता सम्प्रति न्यूनीभूता अस्ति। विश्व बैंक पूंजेः न्यूनताम् अभिलक्ष्य वित्तमंत्री अरुण जेटली पूंजेः आवश्यकतां सबलं प्रत्यपादयत्। तेनोदीरितं यत् लक्ष्यमिदं अधिगन्तुं कतिपय डॉलर मित धनस्य आवश्यकता भविष्यति।
स्वच्छ भारत अभियानस्य सफलतायै जनानां मध्ये जागरूकता प्रसारणीया यतो हि आन्दोलनमिदं जन आन्दोलनत्वेन भवेत् नगर विकास मन्त्रिणा वेंकैया नायडुना गतदिने इदं व्याहृतम् अशेषेऽपि देशे दुर्गापूजा सोत्साहं ससर्धं चामान्यते अद्य दिव्याः दुर्गायाः सिद्धिदात्रीरूपस्य अर्चना विधीयते वार्ता संस्करणमेतत् सम्पद्यते अधुना अभिनव वार्ताभिः सह पुनः उपस्थास्यामः भूयात् तावत् मङ्गलम्।